पुरुष सूक्त। सहस्रशीर्षां पुरुष सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा त्यत्तिष्ठद्दशाङ्गुलं। पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषाणो यदन्येनातिरोहति। एतावानस्य महिमा तोजायांश पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदयत्पुरुष पादोऽस्येहाभवत् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि। तस्माद्विराळ जायत विराजो अधिपुरुषः स जातो अत्यरिच्छत् पश्चाद्भूमिमथो पुरः। यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म ईद्म शरद्धविः। तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये। तस्मात् यज्ञात् सर्वहुत संभृतं पृषताज्यं पशून्तां चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये। तस्मात् यज्ञात् सर्वहुत ऋचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् यजुस्तस्मादजायत। तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः। यत्पुरुषं व्यदधु कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु काउरुपादा उच्येते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः उरु तदस्य यद्वैश्य पदभ्यां शूद्रो अजायत। चन्द्रमा मनसो जात चक्षो सूर्यो अजायत। मुखाद् इन्द्रश्च अग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽद्यो समवर्तत। पदभ्यां भूमिर्दिशश्रोत्रात् तथा लोकाव अकल्पयन्। सप्तास्यासन् परिधयस्त्री सप्तः समिधः कृताः। देवा यद्यज्ञं तन्वाना अबध्नन् पुरुषं पशुं। यज्ञेन यज्ञमयजन्त देवास्थानि धर्माणि प्रथमान्यासन्तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्या सन्ति देवाः।